ॐ श्रीगुरुभ्यो नमः श्रीपाद श्रीवल्लभस्तोत्रमु ब्राह्मण्य प्रेतस्तत्याय मुङ्क्षुभिक्षान्नतोऽभूत् प्रेतस्तस्यायः भूत् विस्मृत्यास्मान् सगाढं निदद्रौ श्रीपादद्रौ आपदाहा निद्रौ आस्याम् वां प्रवजन्नप्रजान्यः कृत्वा स्वङ्गान्तञ्चचाचार्यमान्यः विस्मृत्यस्मान् किं स गाढं निदद्रौ सार्भामत्तुं योद्यदा स्त्री तस्य दुःखं हर्तुं त्वं स्वयम् तत्सुतस्याः विस्मृत्यास्मान् किं सगाढं निदद्रौ राज्यं यो ददासु निन्येजकाय प्रीतोसत्यायक् स्वगुप्त्यै नृकायः विस्मृत्यास्मान् किं सगाढं निदद्रौ प्रेतं विप्रं जीवयित्वास्तदूर्तिं यश्चक्रेदि पालनीं स्वीयकीर्तिं विस्मृत्यास्मान् किं सगाढं निदद्रौ